वन्दे बालदिवाकदद्युतिनिभं देवारिगर्वापहं देवेन्द्रप्रमुखप्रशस्य यशसं दे दीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं तत्त्वावबोधप्रियं संरक्तायुतलोचनं पवनजम् पीताम्बरालङ्कृतम् आञ्जनेयं महावीरं ब्रह्मविष्णुशिवात्मकं तरुणार्कप्रभं शान्तं रामदूतं नमाम्यहम् ॐ हारिने श्रीहनुमते अकस्मादागतो पात नाशनायनमुस्तु ते सीतावियुक्त श्रीरामशोकदुःखभयापः तापत्रयोपसंहारिम् आञ्जनीय नमोस्तुते आदिव्याधिमहामारि ग्रहपीडापहारिणे प्राणापहर्त्रे दैतानां रामप्राणात्मने नमः संसारसागरात सम्भ्रातचारिणा चरणागतमत्यानाम् शरण्याय नमो नमः राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभयाग्निसञ्चन्ने शत्रुसङ्घसमाकुले शरणाधिशरण्यायवादात्मजनमोऽस्तु ते प्रभाते वा प्रदेशो वा ये स्मरन्त्वञ्जनात्मजम् अर्थसिद्धिं य प्राप्नुवन्ति न संशयः प्रभाते वा प्रदोषे वा ये स्मरन्तित्मजम् अर्थसिद्धिं यशप्रज्ञां प्राप्नुवन्ति वशंशयः कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् सदा वज्रदेहाय कालाग्नि रुद्रयामित तेजसे नमः प्लवङ्गसैन्यानां प्राणरूपाय ते नमः दुष्टदैत्यमहादत्पदळनाय महात्मने ब्रह्मास्त्रस्तम्भावयक्ष शिरश्चेत्रे नमो नमः दुष्टदै च महा महा ब्रह्मास्त्रस्तम्भवाय महात्मनि ब्रह्मास्त्रस्तम्भवायच्छिरश्चेत्रे नमो नमः अञ्जनावरपुत्राय रामेष्टाय महात्मनि सर्वलोकैकवीराय भविष्यद्ब्रह्मिणे नमः मर्कटेशमहोत्साहः सर्वशोकविनाशन चत्रुं संहर मां रक्ष श्रियं दापय मे प्रभु विभीषणकृतं स्तोत्रौ प्रभातेयपटे नरः सर्वकार्याणि सिद्ध्यन्ति जयस्तस्य करे स्थितः सर्वानिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभम् लङ्काद्वीपभयङ्करशुभकरं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेव विनुतं कातुसदूतं भजे बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता अजाज्ञो वाक् पटुत्वं च हनुमत्स्मरणाद्भवेत् हनुमानञ्जनासूनु वायुपुत्रो महाबलः बुद्धिसिद्धिप्रदाता च सदा रक्षतु पावनी बुद्धिसिद्धिप्रदाता च सदा रक्षतु पावनी। इति श्रीविभीषणकृत आञ्जनेयस्तोत्रं सम्पूर्णम् वन्दे बालदिवाकद्युतिनिभं देवारि गर्वापहम् देवेन्द्रप्रमुखप्रशस्य यशसं दे दीप्यमानं रुच्रीवादिसमस्तवानरयुतं तावबोधप्रियं संरक्तायुतलोचनं पवनजं पीताम्बरालङ्कृतम् आञ्जनेयं महावीरं ब्रह्म विष्णु ब्रह्मविष्णुशिवात्मकं तरुणार्कप्रभं शान्तं रामादूतं नमाम्यहम् ॐ आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतो पातनाशनायनमुस्तु ते सीतावियुक्त श्रीरामशोकदुःखभयापः तापत्रयोपसंहारिम् आञ्जनेय नमोस्तु ते आदिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहर्त्रे दैतानाम् रामप्राणात्मने नमः संसारसागरागर्तसम्भ्रातचारिणा शरण्याय नमो नमः राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभयाग्निसञ्चन्ने शत्रुसङ्घसमाकुले चरणातिशरण्यायवादात्मजनमोऽस्तु ते प्रभाते वा प्रदेशो वा ये स्मरं त्वं जनात्मजम् अर्थसिद्धिं यसप्रज्ञां प्राप्नुवन्ति न संशयः प्रभाते वा प्रदोषे वा ये स्मरन् चञ्जनात्मजम् प्नुवन्ति वशंशयः कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनूमन्तं तेषां नास्ति विपत् सदा वज्रदेहाय कालाग्नि रुद्रयामि नमः प्राणरूपायते नमः दुष्टदैच्य महादर्प दणनाय महात्मनि ब्रह्मास्त्रस्तम्भावयक्ष शिरश्चेत्रे नमो नमः दुष्टदैच्य दणनाय महात्मने ब्रह्मास्त्रस्तम्भवायच्छिरश्चेत्रे नमो नमः अञ्जनावरपुत्राय रामेष्टाय महात्मनि सर्वलोकैकवीराय भविष्यद्ब्रह्मिणे नमः मर्कटेशमहोत्साह सर्वशोकविनाशन चत्रुं संहर मां रक्ष श्रियं दापय मे प्रभु विभीषणकृतं स्तोत्रौ प्रभातेय पटे नरः सर्वकार्याणि सिद्ध्यन्ति जयस्तस्य करे स्थितः सर्वानिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभम् लङ्काद्वीपभयङ्करसुभकरं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेव विनुतं कातु भजे बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता जाज्ञो वाक्पटुत्वं च हनुमत्स्मरणाद्भवेत् हनुमानञ्जनासूनु वायुपुत्रो महाबलः बुद्धिसिद्धिप्रदाता च सदा रक्षतु पावनी बुद्धिसिद्धिप्रदाता च सदा रक्षतु इति श्रीविभीषणकृत आञ्जनेयस्तोत्रं सम्पूर्णम् वन्दे बालदिवाकदयुतिनिभं देवारिगर्वापहम् देवेन्द्रप्रमुखप्रशस्य यशसं देदीप्यमानं रुच्रीवादिसमस्तवानरयुतं तद्वावबोधप्रियं संरक्तायुतलोचनं पवनजं पीताम्बरालङ्कृतम् आञ्जनेयं महावीरं। ब्रह्म विष्णु ब्रह्मविष्णुशिवात्मकं तरुणार्कप्रभं शान्तं रामादूतं नमाम्यहम् ॐ आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोपातनाशनायनमुस्तु ते सीतावियुक्त श्रीरामशोकदुःखभयापः तापत्रयोपसंहारिम् आञ्जनेय नमोऽस्तु ते आदिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहर्त्रे दैतानाम् रामप्राणात्मने नमः संसारसागरमर्तगर्तसम्भ्रातचारिणा शरणागतमत्यानां शरण्याय नमो नमः राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभयाग्निसञ्चन्ने शत्रुसङ्घसमाकुले चरणाधिशरण्यायवादात्मजनमोऽस्तु ते प्रभाते वा प्रदेशो वा ये स्मरं त्वं जनात्मजम् अर्धसिद्धिं यशप्रज्ञां प्राप्नुवन्ति न संशयः प्रभाते वा प्रदोषे वा ये स्मरन्त्यञ्जनात्मजम् अर्धसिद्धिं यशप्रज्ञाम् प्नुवन्ति वशंशयः कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनूमन्तं तेषां नास्ति विपत् सदा वज्रदेहाय कालाग्नि रुद्रयामि तेजसे नमः प्राणरूपायते नमः दुष्टदैत्यमहादर्प महादर्प दणनाय महात्मनि ब्रह्मास्त्रस्तम्भावयक्ष शिरश्चेत्रे नमो नमः दुष्टदैत्यमहादर्प दलनाय महात्मनि ब्रह्मास्त्रस्तम्भवायच्छिरश्चेत्रे नमो नमः अञ्जनावरपुत्राय रामेष्टाय महात्मने, महात्मने सर्वलोकैकवीराय भविष्यद्ब्रह्मिणे नमः मर्कटेशमहोत्साह सर्वशोकविनाशन शत्रुं संहर मां रक्ष श्रियं दापय मे प्रभु विभीषणकृतं स्तोत्रौ प्रभातेयपटे नरः सर्वकार्याणि सिद्ध्यन्ति जयस्तस्य करे स्थितः सर्वानिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभम् लङ्काद्वीपभयङ्करसुभकरं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेव दे विनुतं कातु भजे बुद्धिर्बलं यशो निर्भयत्वमरोगता जाज्ञो वाक्पटुत्वं च हनुमत्स्मरणाद्भवेत् हनुमानञ्जनासूनु वायुपुत्रो महाबलः बुद्धिसिद्धिप्रदाता च सदा रक्षतु पावनी बुद्धिसिद्धिप्रदाता च सदा रक्षतु पावनी इति विभीषणकृत आञ्जनेयस्तोत्रं सम्पूर्णम्